बुद्धिचातुर्यम् आसीत् चन्द्रशर नाम कच्चित् सरोवरः। सरोवरतीरे शशयूथ निवसत्। तस्य शिलमुख नाम राजासीत्। तस्य विजय नाम एकः अतिचतुरः अमात्यः आसीत्। एकदा कतपि गजमुथ जलं शातुं तत् सरोवरम् आगच्छन्। चतुर्दन्तः नाम गजः तस्य यूथप आसीत्। गजः जलं पीत्वा अतृप्तन्। इतस्ततः विचरन्तः गजाचरणतलेषु अनेकान् शशकान् चूर्णितवन्तः। शिलिमुख अखिद्यत्। स अमात्यं विजयं चतुर्दन्तेन सह वार्तालापाय प्रेषितवान्। विजयः गजेन्द्रसमीपं गत्वा अकथयत्, अहं चन्द्रदेवस्य दूतः अस्मि। चन्द्रदेवः संदिशति चन्द्रशरः मम निवासस्थानम् अस्ति। तत्र शशाः वसन्ति। त्वया मम शशा नाशित्वा अस्य अपराधस्य फलं तं अवश्यमेव प्राप्स्यसि इति श्रुत्वा भीतः गजेन्द्रः अभवत्। भगवान् चन्द्रः मम आदरणीयः। अहं क्षमा प्रार्थये। चन्द्रदेवः मम अपराधं क्षम्यताम्। विजयः तम् अवदत्, मया सह आगच्छ, देवस्य दर्शनं कुरु। चतुर्दन्तेन तेन सह सरोवरसमीपम् आगच्छत्। स सरोवरजले चन्द्रप्रतिबिम्बम् अपश्यत्। तं दृष्ट्वा गजेन्द्रः भयात् अकम्पत्। कम्पसमाकुलः गजेन्द्रः चन्द्रदेवं प्रणम्य क्षमाम् अयाचत्। वयं भूयः एवं न करिष्यामः इति अवदत् च। इदम् उक्त्वा गजेन्द्रः यूथेन सह वनम् अगच्छन्। पुनः च सरोवरं न प्रत्यागच्छत्।